अथेश्वरस्तुति अथेश्वरस्तुति प्रार्थनोपासना प्रार्थनोपासनाः ॐ विश्वानि देव सवितर् ॐ विश्वानि देव सवितर् दुरितानि परासुव दुरितानि परासुव यद्भद्रं तन्न आसुव यद्भद्रं तन्नासुव ॐ हिरण्यगर्भः ॐ हिरण्यगर्भः समवर्तताग्रे समवर्तताग्रे ॐ हिरण्यगर्भः समवर्तताग्रे ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् भूतस्य जातः पतिरेक आसीत् तदाधार पृथिवीन्द्यामुते मां कस्मै सदाधार पृथिवीन्द्यामुते मां कस्मै देवाय हविषा विधेम देवाय हविषा विधेम देवाय हविषा विधेम देवाय हविषा विधेम ॐ य आत्मदा बलदा ॐ य आत्मदा बलदा यस्य विश्वमुपासते यस्य विश्व उपासते प्रशिशय्यस्य देवाः प्रशिशय्यस्य देवाः यस्य छायामृतं यस्य छायामृतं यस्य प्रत्यक्कस्मै मृत्युः कस्मै देवाय हविषा विधेम देवाय हविषा विधेम ॐ यः प्राणतो निमिषत ॐ यः प्राणतो निमिषतो महित्वैक महित्वैका निद्राजा जगतो बभूव निद्राजा जगतो बभूव जगतो बभूव जगतो बभूव ईशे अस्य य ईशे अस्य पदश्चतुष्पदः कस्मै द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम देवाय हविषा विधेम ॐ ये नद्यो रुग्रा ॐ ये नद्यौ रुग्रा पृथिवी च दृढा पृथिवी च दृढा येन स्वस्तभितै येन नाकः येन स्वस्थभितै येन नाकः यो अन्तरिक्षे यो अन्तरिक्षे रजसो विमानः कस्मै रजसो विमानः कस्मै देवाय हविषा विधेम देवाय हविषा
विधे